ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। तत्र 12 पाठः तद्धितेषु अपत्याधिकारप्रकरणस्य गतपाठः अस्माकं प्रवृत्तः। अस्मिन् पाठे आदौ तु अस्माभिः वार्तिकं पठितं। तत्र वृद्धस्य च पूजायामिति वक्तव्यम् इति तस्य वार्तिकस्य अवशिष्टः विचारः कृतः। ततः परं यूनश्च कुत्सायां गोत्रसंज्ञेति वाच्यम् इति तत्र गार्ग्यो जाल्मः इत्यादयः प्रयोगाः साधिताः। ततः परम् अस्माभिः सूत्रम् आरब्धं वर्तते एको गोत्रे इति। एको गोत्रे इत्यस्य सूत्रस्य तत्र अस्माभिः अर्थः दृष्टः। यत् गोत्रे एकः एव अपत्यप्रत्ययः स्यात् इति। गोत्रञ्च किं भवति इति अस्माकं पूर्वं स्पष्टता अस्ति एव। अपत्यं पौत्रप्रभृतिगोत्रम् इति पूर्वम् अस्माभिः ज्ञातम्। तत्र का आपत्तिः नाम उपगोः गोत्रापत्यं नाम तदेव पुत्रस्य पुत्रः यः वर्तते तस्य पुत्रस्य पुत्रः पुनः तस्य पुत्रस्य पुत्रः पुनः तस्य पुत्रस्य पुत्रः एवम् अग्रे अग्रे गोत्रापत्येषु गोत्रापत्यप्रत्ययस्य कथनाय अग्रे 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 काचित् प्रत्ययपरम्परा उत्पद्येत। तस्याः प्रत्ययपरम्परायाः उत्पत्त्या अनिष्टानि प्रयोगानि तत्र अनिष्टानि रूपाणि लभ्येरन् यानि तु नापेक्षितानि स्युः। तत्र सूत्रार्थकरणसमये अपत्यग्रहणस्यापि अस्माभिः प्रयोजनं विशिष्टं पठितं। किञ्च तत्र उपगोः अपत्यम् इत्यस्मिन् अर्थे तस्यापत्यम् इत्यनेन तत्र औपगव इति शब्दः भवति। ततः औपगवस्य अपत्ये विवक्षिते पुनः तत्र नाम औपगव इति अकारान्तत्वात् अत इञ इत्यनेन इञ इति प्रत्ययः स्यात्। पुनः औपगवि इति रूपं स्यात्। पुनः औपगोः तत् औपगवेः अपि अपत्यं नाम तस्यापि अपत्यं यद् वर्तते एवं खलु। यः तृतीयस्थाने औपगविः इति लब्धः वर्तते नाम तृतीयस्थाने तु वस्तुतः गोत्रापत्यभूतः एव वर्तते यतः तत्र अपत्यं पौत्रप्रभृति इति उक्तं। परन्तु तस्यापि पुत्रः यः वर्तते तस्य तर्हि अकारान्तत्वात् तत्र इञ स्यात् औपगविः इति अनिष्टः प्रयोगः स्यात्। तर्हि तत्र एवं रीत्या तत्र अनिष्टानां प्रत्ययानाम् उत्पत्तिः तत्र स्यात्। एवं तत्र व्याख्यात्रा उक्तं तत्र अन्तिमपङ्क्तिद्वयं यदि पठामः तदा स्पष्टता इतोपि भवति। नाम वयं कस्मिन् प्रसङ्गे आस्म तत्र किं कथयति सः स च वस्तुतः अणेव न त्विञ नाम तत्र ततः अपि पूर्वं किञ्चित् गच्छामः यदि तत्र व्याख्यायामेव उच्यते। तथा च तत्र अनिष्टप्रत्ययद्वयनिवृत्तये एको गोत्रे अपत्यप्रत्ययः स्यात् इति। एकः एव प्रत्ययः तत्र स्यात् इति अस्माभिः गतपाठे चर्चितमेव। किञ्चित् अग्रिमपाठे प्रवेशनाय गतपाठस्य स्मरणमात्रम् इदं वर्तते तावदेव। स्यात् इति अनपत्येपि उपगोः तृतीये अपत्यप्रत्ययः विधीयते। स च वस्तुतः अणेव न तु इञ अदन्तत्वाभावात् इति। विहिते च तस्मिन् औपगवात् इञ अपि निवर्तते। गोत्रे बुबोधयिषिते
एकस्य एव अपत्यप्रत्ययस्य विधेः। अतः प्रत्ययद्वयमाला निवर्तते। नाम एवं रीत्या प्रत्ययद्वयस्य या माला इव जायमाना आसीत् तस्याः मालायाः निवर्तनं भवति। सा नाम प्रत्ययद्वयस्य प्राप्त्या अनिष्टानि रूपाणि अस्माकं सविधे न लभ्यन्ते, इष्टमेव रूपं लभ्यते। उपगोः गोत्रापत्यं वा भवतु, गोत्रापत्येषु यः कोऽपि वा भवतु, नाम पौत्रः भवतु, तस्यापि पुत्रः, तस्यापि पुत्रः, तस्यापि पुत्रः, सः सर्वोऽपि शतसङ्ख्याकः पुत्रो वा स्यात् अथवा शततमः तत्र पुत्रस्य पुत्रः एवं परम्परायां वा स्यात्, सोऽपि उपगोः नाम गोत्रापत्यत्वेन व्यवहर्तव्यश्चेत् तत्र औपगवः इत्येव प्रयोगः कर्तव्यः इति तत्र अर्थः। एतावत् पर्यन्तम् अस्माभिः गतपाठे तत्र कश्चन विचारः कृतः। ततः तत्र अग्रे वयं पठिष्यामः। इदानीं 13 पाठः तद्धितप्रकरणस्य आरब्धः भवति। अस्मिन् 13 पाठे अग्रिमां पङ्क्तिमादाय व्याख्यातुः अग्रे वयं गच्छामः। विषयः सः एव प्रवर्तते। एको गोत्रे इति सूत्रमेव अस्माभिः पठ्यमानं वर्तते। तत्रैव विचारः क्रियमाणः वर्तते। कथयति, एवम् उपगोः चतुर्थे विवक्षिते। नाम उपगोः तत्र प्रथमः उपगुः, द्वितीयः तस्य पुत्रः, तृतीयः तस्य पुत्रः, तस्यापि पुत्रः यः सः चतुर्थः, एवं खलु। एवम् उपगोः चतुर्थे विवक्षिते तस्य उपगुं तत्पुत्रञ्च प्रति, नाम कः यः चतुर्थे स्थाने वर्तते, यदि चतुर्थस्य विवक्षा वर्तते तर्हि प्रथमः कः उपगुः, द्वितीयः कः उपगोः अपत्यम् औपगवः यः वर्तते, तत् कथयति, उपगुं तत्पुत्रञ्च प्रति अपत्ययत्वाभावात्, नाम तस्य तत्र अपत्यत्वं नास्ति इति अयं विचारः अस्माभिः प्रथमं पक्षमादाय क्रियमाणम् अस्ति। नाम तत्र पुत्रशब्देन केवलः पुत्र एव, न तु तस्यापि पुत्रः अथवा तस्यापि पुत्रः इति प्रथमः पक्षः। कोशानुसारी पक्षः, यश्च तत्र पूर्वं खण्डितः, नाम तत्र भाष्यविरोधः वर्तते इति कृत्वा। द्वितीयः पक्षस्तु भाष्यानुसारी वर्तते। वैयाकरणानां स्वकीयः सः कश्चन पक्षः, अथवा तथा प्रयोगान् दृष्ट्वा वैयाकरणैः सः सिद्धान्तः प्रतिपादितः यत् पुत्रशब्देन अपत्यासाधारणाः सर्वे प्रपौत्रादयः सर्वेपि अग्रे तेषां यावन्ति अपि अपत्यानि भवन्तानि सर्वाणि अपि पुत्रशब्देन ग्राह्यानि इति तत्र प्रथमः पक्षः, नाम पुत्रः एव अपत्यम् इति प्रथमः यः पक्षः, तं प्रथमं पक्षम् आदाय वयं चिन्तनं कुर्वन्तः स्मः इत्यपि न विस्मर्तव्यं। द्वितीयं पक्षम् आदाय अपि कथम् आपत्तिः अनिष्टापत्तिः भवति तं पक्षम् आदाय तु अग्रे चर्चा भविष्यति। अतः अत्र श्रोतृभिः भवद्भिः अवधानं कर्तव्यम्। आम्, तर्हि किं कथयति, अवधानेन पुनः पङ्क्तेः श्रवणं भवतु। एवम् उपगोश्चतुर्थे विवक्षिते तस्य, नाम चतुर्थे स्थाने विद्यमानः यः वर्तते, पौत्रस्य पुत्रः, एवं रीत्या तस्य उपगुं तत्पुत्रञ्च प्रति, प्रथमः यः वर्तते उपगुः, द्वितीयः वर्तते तस्य पुत्रः, तं पुत्रञ्च प्रति अपत्यत्वाभावात्, तस्य सः अपत्यभूतस्तु नास्ति एव, एवं खलु। कुतः? यतः पुत्र एव अपत्यमिति प्रथमपक्षम् आदाय यदि चिन्तयामः तर्हि प्रत्यत्वाभावात् पौत्रं प्रति एव अपत्यत्वात् खलु अपत्यत्वात् पौत्रं प्रति एव अपत्यत्वात् औपगविशब्दात् यञोश्च इति फकी प्रकृतित्रयात् अनिष्टाः औपगवायनः इति प्रत्ययमाला स्यात् इति पङ्क्तेः आशयं पश्यन्तु। नाम उपगोः यः पौत्रः वर्तते, एवं खलु, तस्य पौत्रस्य खलु सः पुत्रः यः चतुर्थे स्थाने वर्तते इति भावः। तदेव कथयति। नाम
उपगुं तत्पुत्रं च प्रति अपत्यत्वस्य अभावः, नाम तस्य अपत्यत्वं नास्ति, कदा यदा पुत्रः एव अपत्यत्वेन स्वीक्रियते। परन्तु अग्रे पश्यन्तु, पौत्रं प्रति एव अपत्यत्वात्, नाम तृतीयस्थाने यः वर्तते पौत्ररूपः, तस्य एव खलु अपत्यभूतः कः? सः चतुर्थः, एवं खलु। पौत्रं प्रति एव अपत्यत्वात् औपगव, तत्र औपगविशब्दात् इति, एवं खलु। प्रथमः उपगुः, द्वितीयः औपगवः, तृतीयः नाम तदेव इयन्तात् फक् इयन्तात् फिञ् इति भवति खलु, इति पूर्वम् उक्तं। तर्हि तत्र औपगविशब्दात्, नाम औपगवि इति, तत्र फिञ् प्रत्ययविधानेन औपगवि इति शब्दः सिद्ध्यति। तस्मात् शब्दात् ञञोश्च इति फकि, एवं खलु। ञञोश्च इत्यनेन सूत्रेण पुनः फक् स्यात्। चतुर्थस्य स्थानस्य एषः विषयः वर्तते। इयन्तात् फक् भवति इति, एवं खलु। फकि प्रकृतित्रयात् अनिष्टाः औपगवायनः, नाम तर्हि चतुर्थं वक्तुं कः प्रत्ययः वक्तव्यः, कः प्रयोगः व्यवहर्तव्यः इति चेत् औपगवायनः इति प्रयोगः तत्र वक्तव्यः इति प्रत्ययत्रयमाला स्यात्। तर्हि अत्रैव स्पष्टता कर्तव्या, यतोहि अग्रे कथं प्रत्ययत्रयमालायाः प्राप्तिः, तस्याश्च परिहारः, मूलेपि ये विषयाः वक्ष्यन्ते तेषाम् अत्र स्पष्टता अपेक्षिता, अन्यथा अग्रे क्लेशः भविष्यति। अतः व्याख्याता अग्रे सौकर्यं भवतु भवताम् अध्येतॄणां, तदर्थम् आदौ अत्रैव स्पष्टतां कुर्वन् अस्ति। तर्हि कथं प्रत्ययत्रयमाला प्रवृत्ता इति चेत् उपगोः अपत्यम् अण्, एवं खलु। अण्णन्तत्वात् इञ्, इञन्तत्वात् तत्र इदं किम् अस्माकं फक् इति प्रत्ययः यः वर्तते तस्य प्रवृत्तिः अत्र जाता। एवं च प्रत्ययत्रयमाला या प्रवर्तते तस्याः माला, सा माला अनिष्टा अस्ति। अतः औपगवायनः इत्यादीनि यानि रूपाणि सन्ति तानि रूपाणि अपि अनिष्टानि एव सन्ति। तेषां रूपाणां नास्ति अपेक्षा, औपगवः इत्येव प्रयोगः तत्र अपेक्षितः इति अत्र प्रतिपादितम्। अग्रे कथयति, उपगोः पञ्चमे विवक्षिते, नाम मूलपुरुषात् पञ्चमे स्थाने यः वर्तते, एवं खलु। पञ्चमे विवक्षिते तु, नाम तत्र पञ्चमे विवक्षिते कथं प्रत्ययमाला प्राप्ता भवति इति एतस्मिन् विषये कथयति। तद् आरम्भात् वयं पश्यन्तः स्मः खलु, कथं प्रत्ययद्वयस्य माला प्राप्यते। तदनन्तरम् अधुनैव अस्माभिः दृष्टं प्रत्ययत्रयस्य माला प्राप्यते। इदानीं पञ्चमे विवक्षिते प्रत्ययचतुष्टयमाला, नाम प्रत्ययचतुष्टयस्य माला अत्र प्राप्नोति, नाम प्रत्ययानां माला एव काचित् अत्र निर्मिता भवति, अनिष्टानि रूपाणि च उपलभ्यमानानि भवन्ति इत्यर्थः। तत्र कथयति, उपगोः पञ्चमे विवक्षिते तु औपगवायनशब्दात् ई, नाम तदेव तत्र चतुर्थस्थानं यावत् अस्माभिः औपगवायन इति शब्दः खलु साधितः, अतः पुनः तस्य अकारान्तत्वं लब्धम्। अतः तस्मात् ई, नाम अत ई इत्यस्मात् ई इति प्रत्ययः भविष्यति खलु। औपगवायनिः इत्येवं प्रकृतिचतुष्टयात् प्रत्ययचतुष्टयमाला स्यात् इति, नाम तर्हि तत्र पञ्चमं वक्तुम् औपगवायनिः इति रूपम् आयास्यति। तच्च तदेव अणः आरभ्य, नाम उपगोः अपत्यम् औपगवः इति अण्णन्तादारभ्य पुनः तत्र इञ, पुनः तत्र फक्, पुनः अकारान्तात् पुनः इञ, एवं रीत्या तत्र अनिष्टाः प्रत्ययाः लभ्यन्ते। प्रत्ययचतुष्टयम् अत्र लभ्यते। प्रत्ययचतुष्टयप्रयोगेन, प्रत्ययचतुष्टयस्य प्रयोगद्वारा तत्र औपगवायनिः इति अनिष्टः प्रयोगः अस्माकं सविधे प्राप्यते इति पञ्चमे विवक्षिते सति एवं रीत्या तत्र प्रत्ययमाला प्राप्ता भवति इत्युच्यते। अग्रे कथयति, षष्ठे तु, खलु इदानीम् उपगोः षष्ठः यदि विवक्षितः, उपगोः पुत्रस्य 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 पुत्रः, एवं रीत्या षष्ठः यदि विवक्षितः तर्हि कथं किं भवति इति कथयति। षष्ठे तु औपगवायनि शब्दात् फकि, एवं खलु। पुनः फक् तत्र प्राप्तः भवति केन, ञञोश्च इत्यनेन। तथा पूर्वम् अस्माभिः
उक्तमेव। फकि औपगवायनायन इति पश्यन्तु। औपगवायनि फक्, औपगवायनि फ स्थाने आयनादेशः, औपगवायनि आयन। पुनः औपगवायनि इत्यत्र इकारस्य लोपः, औपगवायन आयन मेलनेन औपगवायनायन इत्येवं कथयति अग्रे। प्रकृतिपञ्चकात् नाम पञ्चभ्यः प्रकृतिभ्यः पञ्चप्रत्ययाः स्युः, नाम पञ्चानां प्रत्ययानां माला एव निर्मिता स्यात् अत्र। तदेवं भगिनोः, मया पूर्वं क्वचित् फिञ् इति उक्तः, तत्र भिञः नास्ति प्राप्तिः। फक् इञोः नाम फका इञ आभ्यां प्रत्ययाभ्यामेव फक् फक्केन तद् यञोश्च इत्यनेन, अपि च तत्र इञकेन अत इञ इत्यनेन फग भगिनोः परम्परायां नाम परस्परं तत्र इञन्तात् फक् फगन्तात् इञ, यतः फगन्तात् अकारान्तता सिद्ध्यति, इयन्तात् इकारान्तता सिद्ध्यति। एवं रीत्या अनयोः द्वयोः प्रत्यययोः परम्परायां मूलप्रकृतेः उपगोः कथयति अग्रे, मूलप्रकृतेः उपगोः शततमे नाम अस्माभिः तु अत्र पञ्चशाणामेव अनिष्टता दृष्टा, एवमेव भवन्तः अग्रेपि गन्तुं शक्नुवन्ति। अग्रे पुनः इयन्तात् तत्र फक् फगन्तात् इञ, इयन्तात् फक् फगन्तात् इञ, इयन्तात् फक् फगन्तात् इञ, एवं रीत्या कुर्वन्तः आन्तं यदि गमिष्यति तर्हि तत्र शततमे गोत्रे विवक्षिते कथयति, शततमे गोत्रे विवक्षिते एकोनशतात् प्रकृतिभ्यः, एवं खलु, नाम एकोनशतप्रकृतयः तत्र स्वीकृताः भविष्यन्ति, एकोनशतम् अनिष्टप्रत्ययाः स्युः, नाम तदेव तत्र नवनवतिः प्रत्ययाः अत्र भवन्ति नाम भवेयुः। तर्हि तमः यः प्रयोगः स्यात् सः प्रयोगः कियान् दीर्घः स्यात्, तस्य उच्चारणे एव महान् कालः स्यात्, अथवा अनिष्टता तत्र सः न तदुच्चारणमेव नास्ति, परन्तु तथा कर्तुमपि गच्छामः, नाम सः प्रयोगः एव नास्ति परन्तु तथा व्यवहर्तुमपि गच्छामः यदि, तर्हि तत्र अनिष्टप्रयोगः इति तु अस्ति एव, पुनः एकस्य एव शततमस्य विषये वक्तुं तत्र महत् किमपि गौरवम् अपेक्षितं, गौरवं तत्र उत्पन्नं, गौरवः तत्र उत्पन्नः स्यात्, यस्तु नापेक्षितः। एवं खलु कथयति अत्र तृतीयप्रभृति कस्मिंश्चित् गोत्रे विवक्षिते, एवं खलु, यतः अपत्यं पौत्रप्रभृतिगोत्रम् इत्यतः पौत्रादीनां नाम पौत्रस्य पुत्रः पुत्रः तस्य पुत्रः तस्य पुत्रः इत्येवं रीत्या सर्वेषां गोत्रसंज्ञा अस्ति एव खलु, तद् कथयति। तृतीयप्रभृति नाम तृतीयादारभ्य कस्मिंश्चित् गोत्रे विवक्षिते, नाम यः कोऽपि गोत्रसंज्ञकः अग्रे यदि अस्ति, उपगुं प्रति अनपत्येऽपि, नाम सः उपगोः अनपत्यभूतस्तु नास्ति, नाम उपगोः अपत्यरूपस्तु नास्ति, अस्ति तु अनपत्यरूप एव, अनपत्येऽपि तस्मिन् एको गोत्रे इति अणेव भवति, सः अपत्यरूपः नास्ति चेदपि एको गोत्रे इति नियमद्वारा तत्र केवलः अण् इत्येव भवति, एवं खलु, न तु इयादि, अपि च इय अपि च इयन्तात् तत्र फक् फगन्तात् इय, एवं रीत्या प्रत्ययमाला न प्रवर्तते, कुतः एको गोत्रे इति सूत्रारम्भसामर्थ्यात् इति अस्ति सूत्रस्य प्रयोजनम्। एवं खलु अग्रे कथयति यदा तु अपत्यशब्दः, इदानीं द्वितीयः पक्षः आरभ्यते। एतावत्पर्यन्तम् अस्माभिः प्रथमं पक्षमादाय चिन्तनं कृतं। प्रथमः पक्षः कः? प्रथमः पक्षः नाम तदेव अपत्यं, नाम पुत्रः एव अपत्यं, न तु तस्यापि पुत्रः अपत्यं, कस्य? प्रथमपुरुषस्य। सः कः? उपगुः अत्र स्वीकृतः वर्तते अस्माभिः उदाहरणाय। अग्रे कथयति यदा तु अपत्यशब्दः पुत्रपौत्रासाधारणः इति द्वितीयः पक्षः, वैयाकरणानां भाष्यादिसम्मतः पक्षः, तथैव च सर्वत्र स्वीकर्तव्यं, नास्ति आपत्तिः इति तत्र
सः पक्षः यदा स्वीक्रियते तर्हि तं पक्षमादाय इदानीम् अग्रे विचारः क्रियमाणः अस्ति। व्याख्यात्र कथयति, यदा तु अपत्यशब्दः पुत्रपौत्रात् साधारणः तदा यद्यपि उपगोः अनन्तरापत्ये पुत्रे इव पौत्रादिष्वपि तस्यापत्यम् इत्यणि औपगवः इति इष्टं सिद्ध्यति। एवं खलु? यतः ते सर्वेपि इदानीम् अपत्यरूपाः एव वर्तन्ते। के? पुत्रस्य पुत्रो वा तस्य पुत्रो वा तस्य पुत्रो वा कस्मिन् पक्षे? यदा पुत्रपौत्रात् साधारणाः तत्र अपत्यशब्दवाच्याः अथवा अपत्यशब्दत्वेनैव व्यवह्रियन्ते इति। एवं खलु? तर्हि तत्रैव कथयन्नस्ति, तत्र यद्यपि औपगवः इति सिद्ध्यत्येव। कुतः? तस्यापत्यमित्यनेन अण भविष्यत्येव खलु। यथा उपगोः सर्वेपि अपत्यरूपाः एव वर्तन्ते। 100 वा भवेयुः पुत्रस्य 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 एवं कृत्वा, अथवा 200 वा 1000 वा भवेयुः। कस्मिन् पक्षे? पुत्रपौत्रात् साधारणाः अपत्यशब्देन गृह्यन्ते इत्यस्मिन् पक्षे। तर्हि औपगवः इति इष्टं सिद्ध्यति। समीचीनं। यद्यपि सिद्ध्यति तथापि अग्रे कथयति, तथापि उपगोः अनन्तरापत्ये अणि खलु। नाम उपगोः अनन्तरापत्यः कः? नाम उपगोः अपत्यं तस्मिन् अणप्रत्ययः क्रियते अणि सति। औपगवस्य अनन्तरापत्ये खलु। औपगवस्य यः अनन्तरापत्यः वर्तते, नाम कथयति उपगोस्तृतीये विवक्षिते। नाम औपगवस्य अनन्तरापत्यः नाम औपगवस्य अपत्यम्, औपगवस्य पुत्रः इत्यर्थः। सः उपगोः तृतीयः खलु। उपगुः स्वयं प्रथमः, द्वितीयः तत्र तस्य पुत्रः औपगवः, तस्यापि पुत्रः अर्थात् उपगोः पौत्रः खलु। तर्हि कथयति उपगोस्तृतीये विवक्षिते प्रत्ययः अत्र इञ इति योजनीयम्। अस्यां मम सविधे यत् पुस्तकं वर्तते तत्र इञ इति नास्ति, तत्र इञ इत्यस्य योजनं कर्तव्यं। कथयति तत्र मम पुस्तके तत्र पादटिप्पण्यां कथयति सम्पादकः इञप्रत्ययः इति युक्तं भाति। तद् युक्तम् अस्ति एव। कुतः? तथा प्रसङ्गः तत्र अस्ति। कथयति उपगोस्तृतीये विवक्षिते इञप्रत्ययः अनिष्टः प्रसज्येत। नाम इञप्रत्ययस्य तत्र अनिष्टस्य प्राप्तिः स्यादेव। एवं कुतः? अकारान्तात्। सूत्रस्य तु प्रवृत्तिरस्ति। अस्तु, अङ्गीकुर्मः। सर्वेपि इमे तत्र अपत्यभूताः अपत्यरूपाः सन्ति, परन्तु सूत्रक्रमानुसारेण तु इञप्रत्ययः अकारान्तत्वात् प्राप्त एव खलु, वा न वा? तर्हि कथयति इञप्रत्ययः अनिष्टः प्रसज्येत, नाम तस्य अनिष्टस्य प्रत्ययस्य प्राप्तिः स्यात्। एवं खलु? तर्हि किं? तदेव औपगविः इति अनिष्टं रूपं। यथा पूर्वं रूपाणि अनिष्टानि प्रत्ययमाला प्राप्ता, तद्वत् अत्रापि प्रत्ययमालायाः प्राप्तिः स्यात्। यदि अपत्यम् इत्यनेन पुत्रपौत्राः साधारणाः सर्वेपि गृह्यन्ते तर्हि अपि इत्यर्थः। एवं खलु? अग्रे कथयति, एवम् उपगोश्चतुर्थे विवक्षिते। नाम मूलपुरुषः यः वर्तते उपगुः, तस्य चतुर्थस्थानापन्नः यः वर्तते अथवा तस्मात् चतुर्थः यः वर्तते, नाम पौत्रस्य पुत्रः, तस्य विवक्षा यदि कथयति सिद्धेपि उपगोः अणि औपगवे, उपगोः अणि सति औपगवे सिद्धेपि तस्मात् ई औपगविः, औपगवि इति शब्दः यथा साधितः अस्माभिः पूर्वं, नाम तस्य प्रवृत्तिः दर्शिता, तद्वदेव अत्रापि प्रवृत्तिः चिन्तनीया। तस्माद् ई औपगविः इति अग्रे कथयति, तस्मात् फकि औपगवायनः खलु इत्येवं प्रत्ययत्रयमपि कदाचित् प्रसज्येत। एवं रीत्या प्रत्ययस्य प्रवृत्तिः तत्र भविष्यति इति। तत्रापि उपगोः मूलप्रकृतेः अण इष्टः एव, नाम मूलप्रकृतेः यः वर्तते तस्मात् अणेव तत्र इष्टः वर्तते इत्यर्थः। कथयति इञफकौ तु प्रत्ययौ अनिष्टौ, नाम इञप्रत्ययः यः वर्तते, फक् इति च प्रत्ययः यः वर्तते, तत्प्रत्ययस्तु सर्वथा अनिष्टः एव वर्तते इति तयोः अपेक्षा नास्ति। कथयति तथा उपगोश्चतुर्थे विवक्षिते।
इदं चतुर्थस्य विषये उच्यते। द्वितीयस्मात् एकः अनिष्टप्रत्ययः, तृतीयस्मात् अन्यः, नाम यथा पूर्वं प्रत्ययमाला अस्माभिः चर्चिता तद्वदेव अत्रापि इत्यर्थः। तृतीयस्मात् अन्यः इत्येवं प्रकृतिद्वयात् अनिष्टौ द्वौ प्रत्ययौ इति पर्यवस्यति। नाम प्रकृतिद्वयात् अत्र अनिष्टौ द्वौ प्रत्ययौ लभ्येते। कौ तौ तदेव फक् इय, इयन्तात् फक् फगन्तात् इय, एवं रीत्या इत्यर्थः। अग्रे कथयति, एवं पञ्चमे प्रकृतित्रयात् त्रयः प्रत्ययाः इति। एवं किल, तत्र पञ्चमे अपत्ये विवक्षिते, ततः पूर्वं विद्यमानात् प्रकृतित्रयात् त्रयः प्रत्ययाः भविष्यन्ति। तत्र अदन्तात् इय, पुनः इयन्तात् फक्, पुनः फगन्तात् इय, एवं रीत्या अनिष्टानि रूपाणि लभ्येरन् इत्यर्थः। अग्रे कथयति, षष्ठे प्रकृतिचतुष्टयात् चत्वारः प्रत्ययाः इत्येवं, नाम षष्ठः अपत्यभूतः यदि विवक्षितः तर्हि चत्वारः अनिष्टप्रत्ययाः भविष्यन्ति। साक्षात् तद्वदेव यथा अस्माभिः चिन्तनं अपत्यशब्देन केवलः पुत्रः एव गृह्यते इत्यस्मिन् पक्षे कृतम्। एवं खलु। कथयति, तत्र एको गोत्रे षष्ठे का पङ्क्तिः पठिता, षष्ठे प्रकृतिचतुष्टयात् चत्वारः प्रत्ययाः इत्येवं मूलात् शततमे गोत्रे, एषा पङ्क्तिः पठनीया अस्ति। षष्ठे प्रकृतिचतुष्टयात् चत्वारः प्रत्ययाः एतावद् व्याख्यातम् अग्रे, इत्येवं मूलात् शततमे गोत्रे, खलु, मूलात् शततमे गोत्रे विवक्षिते अष्टनवतिः एवं खलु अनिष्टप्रत्ययाः स्युः। नाम अष्टनवतेः प्रकृतिभ्यः अष्टनवतिः अनिष्टाः प्रत्ययाः भविष्यन्ति इति। तत्र एको गोत्रे इति नियमविधिः, नियमसूत्रं भवति, नाम नियमविधानम् इदं वर्तते। गोत्रे एकः एव प्रत्ययः स्यात्, गोत्रे एकः एव प्रत्ययः तत्र विवक्षितः वर्तते, एकस्यैव प्रत्ययस्य तत्र वृत्तिः भवतु इति। अतः एषा समग्रापि प्रत्ययमाला तत्र निवृत्ता भवति। सः चतुर्थो वा पञ्चमो वा शततमो वा सर्वोऽपि औपगवः एव अस्ति, प्रथमस्य उपगुः इति मूलपुरुषस्य कृते इत्यर्थः। अग्रे कथयति, तत्रापि प्रथमातिक्रमणे कारणाभावात् मूलप्रकृतेः यः प्रत्ययः प्राप्तुं योग्यः स एव फलति, स एव इति फलति। नाम तदेव प्रथमप्रकृतिं विहाय, प्रथमा प्रकृतिः या भवति मूलप्रकृतिः उपु इति, तस्याः मूलप्रकृतेः अतिक्रमणं कृत्वा ततः प्रत्यान्तरम् उत्पाद्य पुनः अन्यां प्रकृतिं निर्माय तस्याः प्रकृतेः प्रत्यान्तरं कृत्वा पुनः तस्याः प्रत्यान्तरं कृत्वा एतादृश अतिक्रमणे कारणं किमपि नास्ति। कारणं न तदेव किमपि तत्र प्रयोगाः खलु स्युः, लक्ष्याणि खलु स्युः अस्माकं पुरतः, प्रयोगाः एव न सन्ति तर्हि कथम् एवं प्रत्ययमालायाः निर्माणं कुर्याम। अतः एव तत्र सूत्रकारेण एको गोत्रे इत्युक्तम् इति भावः। एवं खलु मूलप्रकृतेः एव प्रत्ययः प्राप्तुं योग्यः इति फलति, नाम इति सूत्रस्य आशयः वर्तते इत्यर्थः। अग्रे कथयति, सूत्रे एकशब्दः प्रथमपर्यायः इति। एवं खलु, एकशब्दः यः प्रयुक्तः वर्तते सः प्रथमपर्यायः वर्तते। क्व? सूत्रे एको गोत्रे इति, नाम प्रथमात् एकः नाम प्रथमात् प्रकृतेः तत्र एव प्रत्ययः भवति, न तु प्रथमप्रकृतेः एव प्रत्ययः भवति, न तु द्वितीयात्, न तु तृतीयात्, न तु चतुर्थात् इत्यर्थः। अपि च एकः एव प्रत्ययः भवति इत्यपि तत्र अर्थः तु पूर्वम् अस्माभिः दृष्टः एव। कथयति अग्रे, एके मुख्यान्यकेवलाः इत्यमरः, कोशोदाहरणं ददाति। अग्रे कथयति, मुखे भवः मुख्यः अर्थात् प्रथमः, एवं रीत्या
तत्र मुख्यशब्दस्य प्रथमार्थत्वेन प्रतिपादनं प्रकृते कृतं वर्तते व्याख्यात्रा। नाम मुख्यः नाम मुखे भव, मुख्यः नाम प्रथमः। यतः शरीरे प्रथमस्थाने मुखं खलु भवति, अतः कृत्वा एवमेव मुख्यस्य शब्दस्य तत्र प्रथमार्थः ग्राह्यः इति अग्रे उच्यते। एकोऽन्यार्थे प्रधाने च प्रथमे केवले तथा इति कोशान्तरम् इति अन्ये कोशे, अन्यस्मिन् कोशे साक्षादेव एकशब्दस्य ये अर्थाः परिगणिताः तेषु प्रथमार्थोऽपि वर्तते इत्यर्थः। किं तत्र उच्यते? कथं कोशवाक्यम् एकः नाम एकः यः शब्दः, एकः इति पदं तद् अन्यार्थे प्रधाने च प्रथमे केवले तथा एवं रीत्या तेषु परिगणितेषु अर्थेषु प्रथमशब्दः तु परिगणितः एव इति अन्यः कोशः कश्चन। अग्रे कथयति, तथा च मूलप्रकृतेः एव गोत्रे विवक्षिते, नाम मूलप्रकृतिः या वर्तते, प्रथमा प्रकृतिः या वर्तते, ततः एव गोत्रे विवक्षिते, नाम गोत्रसंज्ञकः प्रत्ययः ततः एव भवति इति विवक्षिते स्वयोग्यप्रत्ययलाभः, नाम तस्याः प्रकृतेः यः योग्यः लाभः नाम योग्यः प्रत्ययः वर्तते सः एव प्रत्ययः तत्र एक एव भवति इति व्याख्यान्तरम् इति सूत्रस्य अन्यापि काचित् व्याख्या प्रवर्तते इत्यर्थः। अत्र उभयत्र भेदः अवगन्तव्यः। मूले यः सूत्रार्थः कृतः वर्तते एवं रीत्या प्रकारान्तरेण च एको गोत्र इत्यस्य सूत्रार्थः लब्धुं शक्यते। तत्र उभयत्रापि पुनः चिन्तनं यदि कुर्वन्ति भवन्तः तर्हि उभयथापि सूत्रार्थे कृते अथवा एको गोत्रे इत्यस्य उभयथापि व्याख्याने क्रियमाणे तत्र नाम अपेक्षितः विषयः, अपेक्षितः सिद्धान्तः यः वर्तते सः रक्षितः भवति इत्यर्थः। मूले किमुक्तं? गोत्रे एकः एव प्रत्ययः अपत्यप्रत्ययः स्यात् इत्युक्तं खलु। गोत्रे विवक्षिते एकः एव अपत्यप्रत्ययः स्यात्। एकशब्दः प्रथमवाचकः यदा स्वीक्रियमाणः वर्तते तदा कथं सूत्रार्थः अथवा सूत्रव्याख्या लभ्यमाना वर्तते? नाम मूलप्रकृतेः गोत्रे विवक्षिते स्वयोग्यप्रत्ययः भवति, नाम स्वयोग्यप्रत्ययलाभः भवति। नाम मूलप्रकृतिः या वर्तते, मुख्या प्रकृतिः या वर्तते तस्याः एव प्रत्ययः भवति इति, गोत्रसंज्ञकः प्रत्ययः भवति इति। उभयथापि यदि वयं व्याख्यानम् अस्य सूत्रस्य स्वीकुर्मः उभयथापि अत्र स्पष्टता जायते, सिद्धान्तस्य रक्षणं च भवति। कथञ्चित् एकस्याः प्रकृतेः एकः एव प्रत्ययः प्राप्तः भवति इति अन्या काचित् व्याख्या अस्य सूत्रस्य भवितुम् अर्हति इति अपि विदुषां तत्र मतं वर्तते। अग्रे कथयति, गोत्रे एकः प्रथमः एव शब्दः प्रत्योत्पादकः इति, नाम तस्य नाम प्रतिपादितस्य व्याख्यान्तरस्य तत्र इतोपि सरलतया वदन्नस्ति। नाम गोत्रे एकः प्रथमः एव शब्दः प्रत्ययोत्पादकः, नाम प्रथमा एव प्रकृतिः। उपु इति एषा एव प्रकृतिः गोत्रस्य विवक्षायां प्रत्ययम् अर्हति। तत्र द्वितीया प्रकृतिः प्रत्ययान्तरं कृत्वा तृतीया प्रकृतिः प्रत्ययान्तरं विधाय चतुर्थी प्रकृतिः प्रत्ययान्तरं विधाय एवं रीत्या अन्याः प्रकृतयः अत्र स्वीकर्तुं न शक्यन्ते। मूलादेव अत्र अपत्यार्थकः, मूलप्रकृतेरेव अत्र गोत्रापत्यार्थकः प्रत्ययो भवति इति अर्थः। एतावत्पर्यन्तम् अस्माभिः अत्र यत् श्रुतं तत्तु बुद्धौ स्थापयेम एव, परन्तु इदानीम् अग्रे किम् उच्यमानम् अस्ति तद् द्रक्ष्यामः। एतावत्पर्यन्तं यत् श्रवणं भवद्भिः कृतं तस्य श्रवणस्य फलमिदं भविष्यति यत् तत्र अग्रे यः विचारः उच्यमानः वर्तते व्याख्यात्रा ग्रन्थकारेण च मूले, तस्य स्पष्टता किञ्चित्
झटिति भविष्यति, नाम तत्र क्लेशो न भविष्यति। झटिति इत्यनेन तात्पर्यः क्लेशो न भविष्यति अवगमने। वस्तुतः एतावत्पर्यन्तं यः विषयः व्याख्यात्रा अस्माकं कृते सरलतया बोधितः, सः विषयः एव इदानीम् अग्रे मूलेऽपि उच्यमानः अस्ति। एवं तर्हि किं कथयति पश्यन्तु। तदेतत् सर्वं श्लोकद्वयेन सङ्गृह्णाति इति। इदं सर्वं यद् उक्तं मया अधुनैव, मया नाम व्याख्यात्रा यद् एतावत्पर्यन्तम् उक्तं, नाम कथं प्रत्ययमाला अनिष्टा भवति, एको गोत्रे इत्यस्य सूत्रस्य किं प्रयोजनं वर्तते, कथं प्रत्ययमालायाः निवृत्तिः भवति, तत्र पक्षद्वयमाश्रित्य पुत्रः एव अपत्यमिति पक्षं, पुत्रपौत्रात् साधारणाः सर्वेपि तत्र अपत्यपदवाच्याः इति द्वितीयं पक्षं च आदाय प्रत्ययमालायाः निवृत्त्यर्थं तत्र एको गोत्र इति सूत्रम् इति यद् एतावत्पर्यन्तं प्रतिपादितं तत् श्लोकद्वयेन, नाम तत्र सूत्रस्य प्रयोजनम् इतोपि स्फुटीकुर्वन्, सूत्रस्य प्रयोजनस्य इतोपि स्पष्टतां कुर्वन् तत्र श्लोकद्वयेन अत्र सङ्ग्रहं कुर्वन् वर्तते। नाम किमर्थम् इदं सूत्रम् एको गोत्रे इति अग्रे कथयन् अस्ति। किम् आदौ श्लोकद्वयं पठामि, ततः परं वयं व्याख्यातुः अनुसारं तत्र अन्वयम् अपि द्रक्ष्यामः। पुनः श्लोकद्वयस्य तत्र अग्रे स्वयमपि मूले अपि सः आशयं, तात्पर्यं, व्याख्यानं च ग्रन्थकारः दीक्षितवर्यः कथयिष्यति। एवं तत्र श्लोकद्वयम् एवं वर्तते। गोत्रे स्वैकोनसङ्ख्यानां प्रत्ययानां परम्परा यद्वा स्वद्यूनसङ्ख्येभ्यः अनिष्टोत्पत्तिः प्रसज्यते इति प्रथमः श्लोकः। अपत्यं पितुरेव स्यात् ततः प्राचामपीति च मतभेदेन तद्धान्यै तद्धान्यै एवं रीत्या अग्रेपि स्पष्टतया वक्ष्यते। मतभेदेन तद्धान्यै सूत्रमेतत् तथोत्तरं, नाम एतत् सूत्रं तथोत्तरं, नाम उत्तरसूत्रं च एतदर्थं वर्तते। किमर्थं वर्तते तदर्थम् अस्माभिः श्लोकयोः अनयोः अर्थः अवगन्तव्यः वर्तते। वस्तुतः यदि कथयामि तर्हि अस्माभिः एतावत्पर्यन्तं यद् व्याख्यामाध्यमेन प्रत्ययमाला, अनिष्टप्रत्ययमाला विषये खलु चर्चा कृता। अत्र भवतां सारल्याय श्लोकद्वयस्य सुगमतया बोधाय उच्यते। नाम पूर्वं व्याख्यात्रा एतावद् विस्तृतं व्याख्यानं कृत्वा अस्माकं कृते तत्र प्रत्ययमालायाः प्राप्तिः, तस्याः निवृत्तिः च या उक्ता, तदर्थम् एको गोत्रे इति सूत्रमपेक्षितम् इति यदुक्तं तदेव अत्र एतत् श्लोकद्वयेन उच्यमानं वर्तते। तदस्माभिः अवगन्तव्यं। परन्तु मूलं पठित्वैव व्याख्यात्रा पूर्वं तद्व्याख्यानम् अस्माकं कृते बोधितं, यस्य च अस्माभिः स्पष्टीकरणं कृतं। परन्तु एतद् मूलश्लोकद्वयस्यापि अस्माकं स्पष्टता अपेक्षिता। मूलश्लोकद्वये च किं वर्तते, एको गोत्रे इति सूत्रं किमर्थं वर्तते इत्यस्य विषयः अस्मिन् श्लोकद्वये उक्तः वर्तते। अपि च अस्मात् सूत्रात् अग्रे यत् सूत्रम् अस्माभिः पठयिष्यते, गोत्राद्यून्यस्त्रियां यून्यपत्ये गोत्र प्रत्ययान्तात् एव प्रत्ययः स्यात्, स्त्रियान् तु न योसंज्ञा इत्यादि सूत्रपठनवेलायां, नाम तस्य सूत्रस्यापि, नाम गोत्राद्यून्यस्त्रियाम् इत्यस्य सूत्रस्यापि इदमेव प्रयोजनं वर्तते। प्रत्ययमालायाः निवृत्तिः भवतु, एकस्याः एव प्रकृतेः तत्र प्रत्ययोत्पत्तिः भवतु इति विषयः तत्र विवक्षितः। तस्य च विषयस्य अग्रे, नाम तत्सूत्रम् अपरम् उत्तरसूत्रं यद् वर्तते तस्य सूत्रस्य कापेक्षा इत्यपि अग्रे तत्सूत्रस्य पठनेन स्पष्टता भविष्यति। सद्यः वयम् अत्र विद्यमानस्य श्लोकद्वयस्य तत्र व्याख्यानं द्रक्ष्यामः। आम्, कथयति आदौ अन्वयं बोधयन्नस्ति। कः अत्र व्याख्याता, नाम श्लोके कस्य पदस्य
क्व योजनं कृत्वा भवन्तः तत्र प्रथमस्य श्लोकस्य द्वितीयस्य च अर्थम् अवगच्छन्तु। तत्र आदौ प्रथमश्लोकविषये कथयति, अन्वयविषयं कथयति। किं कथयति? अत्र प्रथमश्लोकान्ते आदौ उक्तवान् तदेतत् सर्वं श्लोकद्वयेन सङ्गृह्णाति, नाम यद्मया सर्वम् उक्तम् एतावता उक्तं मया तश्लोकद्वयेन अत्र सङ्ग्रहं कुर्वन्नस्ति कः ग्रन्थकारः। यद्यपि ग्रन्थकारवचनं पूर्वं व्याख्यातुः वचनम् अनन्तरं, तथापि विषयबोधाय तथा उच्यते तावदेव। आम्, तदेतत् सर्वं श्लोकद्वयेन सङ्गृह्णाति। गोत्रे स्वैकोनेति इति अग्रे पश्यन्तु। कथयति, अत्र प्रथमश्लोकान्ते श्रुतं प्रसज्यते इत्येतत् पदं पूर्वार्धे परम्परा इत्यनन्तरं सम्बध्यते। अवगतं किल? प्रथमश्लोकः कियान्? गोत्रे स्वैकोनसङ्ख्यानां प्रत्ययानां परम्परा यद्वा स्वद्यूनसङ्ख्येभ्यः अनिष्टोत्पत्तिः प्रसज्यते इति खलु प्रथमश्लोकः। तस्मिन् प्रथमश्लोके तत्र क्रियापदं किं वर्तते? प्रसज्यते इति खलु वर्तते। नाम तस्य प्रसज्यते इति क्रियापदस्य सम्बन्धः श्लोकस्य प्रथमा पङ्क्तिः या वर्तते तस्यां प्रथमायां पङ्क्तौ अन्तिमं यत् पदं वर्तते परम्परा, तस्मात् परतः अपि आनीय प्रसज्यते इति क्रियापदं तत्र आनुषङ्गिकतया तत्रापि योजनीयम् इत्यर्थः। एवं खलु? तद् योजयित्वा तत्र अन्वयः कर्तव्यः इत्यर्थः। अर्थात् गोत्रे स्वैकोनसङ्ख्यानां नाम तदनन्तरं तु अन्वयः सरलः एव इत्यर्थः। पश्यन्तु, गोत्रे स्वैकोनसङ्ख्यानां प्रत्ययानां परम्परा प्रसज्यते, एवं रीत्या तत्र अन्वयः कर्तव्यः। तत्रापि प्रसज्यते इत्यस्याः क्रियायाः योजनेन इत्यर्थः। एवं किल? तर्हि अग्रे किं कथयति तत् पश्यामः। अत्र स्वं गोत्रं मूलपुरुष उपग्वपेक्षया यत्सङ्ख्याकं तदपेक्षया एकोनसङ्ख्याकानाम् अनिष्टप्रत्ययानां परम्परा उक्तरीत्या प्रसज्यते इति खलु? नाम अर्थं वदन् अस्ति। किम्? उपरि पश्यन्तु, गोत्रे स्वैकोनसङ्ख्यानां, नाम स्व अपेक्षया एका ऊना वर्तते सङ्ख्या येषाम्, ऊना नाम न्यूना, येषां ते स्वैकोनसङ्ख्याः, तेषां स्वैकोनसङ्ख्यानां प्रत्ययानाम् इत्यस्य खलु विशेषणं तत्। स्वैकोनसङ्ख्यानां प्रत्ययानां परम्परा प्राप्ता भवति इत्यर्थः। एवं खलु? एवं रीत्या विग्रहः ज्ञातव्यः। विग्रहज्ञानानन्तरं पुनः पङ्क्तेः अर्थं व्याख्याता कथयन् अस्ति, तम् अर्थं पश्यन्तु। पुनः पङ्क्तिं पश्यन्तु। अत्र स्वं गोत्रं, स्वकीयं यद् गोत्रं वर्तते, मूलपुरुष उपग्वपेक्षया, नाम मूलपुरुषः कः? उपगु। तस्य स्वकीयं गोत्रं यद् वर्तते, गोत्रं नाम अपत्यं पौत्रभृतिगोत्रं, पौत्रं तस्य पुत्रः तस्य पुत्रः तस्य पुत्रः, एवं रीत्या अग्रे क्वापि यावत् भवितुमर्हति। एवं किल? क्व यावदपि भवितुमर्हति। एवं किल? आं, तर्हि स्वं गोत्रं मूलपुरुष उपग्वपेक्षया, तत्र सन्धिं विधाय लिखितवान् अस्ति, मूलपुरुषोपग्वपेक्षया, अर्थात् मूलपुरुषः यः वर्तते उपगुः, तदपेक्षया यत्सङ्ख्याकं, यत्सङ्ख्याकः सः भवति, यस्यां सङ्ख्यायां सः तस्य गोत्रसंज्ञकस्य क्रमः भवति, तदपेक्षया एकोनसङ्ख्याकानाम् अनिष्टप्रत्ययानां, नाम तस्य अपेक्षया एका सङ्ख्या यदि न्यूना भवति
तत्र तावतानाम् अनिष्टप्रत्ययानां परम्परा एव उक्तरीत्या प्रसज्यते, यथा अस्माभिः पूर्वं व्याख्याने पठितमेव, एवं किल। शतं सन्ति यदि, शततमः यदि गोत्रसंज्ञकः, तर्हि नवनवतेः प्रत्ययानां तत्र प्रवृत्तिः भवति इति तत्र पुत्रः एव पत्यमिति पक्षमादाय, एवं किल। अतः तद् बुद्धौ स्थापनीयम्। अतः सा च प्रत्ययपरम्परा कथं प्राप्ता भवति, अनिष्टप्रत्ययानां परम्परा कथं प्राप्ता भवति, तद्विषये व्याख्यात्रा वयं पूर्वं बोधिताः। कथयति, न तु कदाचिदपि गोत्रे औपगवः इति अनन्तम् इष्टं सिद्ध्यति इत्यर्थः। नाम यदि एको गोत्रे इति सूत्रं न स्यात् तर्हि कदाचिदपि तत्र गोत्रे विवक्षिते सः तृतीयस्थानापन्नः अथवा दशमस्थानापन्नः अथवा शततमस्थानापन्नो वा स्यात् गोत्रसंज्ञकः, तत्र औपगवः इति इत्येव रूपम्, इत्येव प्रयोगः अपेक्षितः। तत्र इति रूपं न लप्स्यते इति, नाम इति अण्णन्तं यद् इष्टं वर्तते, किं कथयति, इति अणन्तं नाम अण्प्रत्ययान्तं यः इष्टः प्रयोगः वर्तते, सः प्रयोगः नैव सिद्ध्यति इति अर्थः तत्र उच्यते। एवं खलु। इति एतावान् अर्थः प्रथमपङ्क्तेः वर्तते। समीचीनम्। अग्रे यद्वेति इति, तत्र मूले किमुक्तं, यद्वा स्वद्यूनसङ्ख्येभ्यः अनिष्टोत्पत्तिः प्रसज्यते इति। नाम स्वद्यूनसङ्ख्येभ्यः इति कोऽभिप्रायः इति चेत्, स्वं गोत्रं नाम तस्य मूलपुरुषस्य उपगुरूपस्य यः गोत्रसंज्ञकः वर्तते, स्वं गोत्रं तद् मूलपुरुषोपग्वपेक्षया, नाम मूलपुरुषः यः वर्तते उपगुः, तस्यापेक्षया यत्सङ्ख्याकं किं गोत्रं तदपेक्षया द्यूनसङ्ख्याकप्रकृतिभ्यः, एवं खलु। नाम तदपेक्षया प्रकृतिद्वयं न्यूनं कर्तव्यं, तावतिभ्यः प्रकृतिभ्यः तत्र तावतां प्रत्ययानाम् अनिष्टानाम् उत्पत्तिः उक्तरीत्या प्रसज्यते इत्यर्थः। नाम पूर्वं यथा उक्तम्, एवं किल। यतः तद् द्वितीयः पक्षः कः, पुत्रपौत्रादयः सर्वेपि तत्र पुत्रपौत्राः साधारणः सर्वेपि अपत्यरूपाः इत्यस्मिन् पक्षे तत्र प्रकृतिद्वयस्य न्यूनता कर्तव्या। तच्च कथं कर्तव्या, तदस्माभिः पूर्वस्मिन् विवरणे ज्ञातं, पठितमेव। यदि शततमः गोत्रसंज्ञकः, तर्हि तत्र अष्टनवतेः प्रकृतिभ्यः अनिष्टा प्रत्ययमाला प्रसक्ता भवति इति तत्र उच्यते। तस्याः निवारणाय एको गोत्रे इति सूत्रमपेक्षितमेव इति। तदेव द्वितीयायाः पङ्क्तेः नाम श्लोकस्य तृतीयस्य चतुर्थस्य पादस्य च अयमर्थः। यद्वा नाम अथवा इति स्वद्यूनसङ्ख्येभ्यः अनिष्टोत्पत्तिः प्रसज्यते इति। एवं खलु। तर्हि अग्रे उच्यते, ननु कथमिदं पक्षद्वयम् इत्यत आह। नाम एवं रीत्या एतत् पक्षद्वयं यद् अत्र चर्चितं, प्रथमः पक्षः कः, क्व गोत्रे स्वैकोनसङ्ख्यानां प्रत्ययानां परम्परा, नाम यत्सङ्ख्याकः तत्र गोत्रपुत्रः अथवा गोत्रापत्यं यत्सङ्ख्याकं, ततः एका सङ्ख्या न्यूना कर्तव्या, तावन्तः प्रत्ययाः प्राप्ताः भवन्ति। अपि च तत्र द्वितीयः पक्षः कः, यत्सङ्ख्याकः गोत्रसंज्ञकः, ततः प्रकृतिद्वयं न्यूनं कर्तव्यं, तावन्तः प्रत्ययाः अथवा तावती प्रत्ययमाला तत्र अनिष्टा प्रसक्ता भवति, प्राप्ता भवति इति। एवं रीत्या पक्षद्वयं कथम् इत्यतः आह किमाह मूले पश्यन्तु। अपत्यमित्यादिमतभेदेन इत्यनन्तरं, नाम तत्र श्लोकद्वये एतस्य पक्षद्वयस्य कथमुत्पत्तिः भवति इति उक्तं वर्तते। तर्हि तत्र किं वर्तते, अपत्यं पितुरेव स्यात् ततः प्राचामिति च मतभेदेन तद्धान्यै सूत्रमेतत् तथोत्तरम् इति कथयति अग्रे। पुत्रः एव अपत्यमिति पक्षे प्रथमः पक्षः उन्मिषति।
पूर्वस्माद् आगच्छन् अयं प्रतिपादयन्नेव अस्ति खलु व्याख्याता। तत्र पूर्वं यद् विवरणं कृतं तत्र प्रथमं पक्षमादाय अपि एतेन विस्तरेण प्रतिपादितम्, अपि च द्वितीयं पक्षमादायापि विस्तरेण तत्र उक्तं। तर्हि तत्र किमुच्यते? आम्, पुत्रः एव अपत्यम् इति पक्षे प्रथमः पक्षः उन्मिषति, नाम प्रथमः पक्षः तत्र उपलब्धः भवति अथवा उत्थितः भवति अथवा अत्र उपस्थितः भवति इत्यर्थः। एवं खलु, पुत्रः एव अपत्यम् इति एकः कश्चन पक्षः, तत्र अयं पक्षः उत्पन्नः भवति। कः? गोत्रे स्वैकोनसङ्ख्यानां प्रत्ययानां परम्परा प्राप्ता भवति, नाम प्रसज्यते सा परम्परा इति एषः पक्षः पुत्रः एव अपत्यम् इति पक्षं यदि स्वीकुर्मः तदा उत्पन्नः भवति इत्यर्थः। अग्रे पुत्रपौत्रात् साधारणे अपत्यशब्दः इति पक्षे तु एवं खलु, यथा पूर्वम् एतेन प्रतिपादितमेव। द्वितीयः पक्षः उन्मिषति इति भावः। द्वितीयः पक्षः कः? यत् प्रथमस्य श्लोकस्य द्वितीयायां पङ्क्तौ उक्तः। कः सः? यद्वा स्वद्यूनसङ्ख्येभ्यः अनिष्टोत्पत्तिः प्रसज्यते इति एषः द्वितीयः पक्षः तत्र प्रसक्तो भवति इति तत्र अर्थः। स च कथं प्रसक्तः भवति इति अस्माभिः गतव्याख्याने विस्तरेण पठितमेव। एवं खलु। अग्रे कथयति तद्धान्यै इति। नाम तस्य उक्तप्रकाराभ्याम् अनिष्टोत्पादनस्य हानिः अर्थात् निवृत्तिः, हानिर्नाम निवृत्तिः अत्र भवति। तदर्थं नाम तद्धान्यै नाम प्रकारद्वयं यदुक्तं, नाम कथं तत्र प्रत्ययपरम्परा प्राप्ता भवति। गोत्रे स्वैकोनसङ्ख्यानां प्रत्ययानां परम्परा प्रसक्ता भवति, अथवा स्वद्यूनसङ्ख्येभ्यः अनिष्टोत्पत्तिः नाम अनिष्टा प्रत्ययपरम्परा प्रसक्ता भवति इति तत्र उक्तं यत् प्रकारद्वयम्। एवं खलु। तद्धान्यै तस्य निवृत्त्यर्थं, तस्य हान्यर्थं सूत्रमेतत् तथोत्तरं, नाम एतत् सूत्रम् अपि च उत्तरसूत्रं वर्तते इत्यर्थः। एवं खलु। तर्हि तत्र कथयति तथोत्तरम् इति इत्यस्य व्याख्यानं करोति। एतत् सूत्रं नाम एको गोत्र इति सूत्रं तु अस्ति एव, परन्तु उत्तरसूत्रमपि इति कथयति। गोत्राद्यून्यस्त्रियाम् इत्युत्तरसूत्रमपि तथा योज्यम् इत्यर्थः। नाम उत्तरसूत्रमपि तथैव तत्र अवगन्तव्यम् इति तत्र उच्यते। तस्य तु विस्तरेण स्पष्टता तत्सूत्रपठनेन एव भविष्यति, परन्तु तस्यापि प्रयोजनम् इदमेव। किं नाम प्रत्ययमाला निवृत्तिः स्यात्। आद्यायाः प्रकृतेः एक एव प्रत्ययः यः विहितः वर्तते स एव भवतु इति अर्थः। एवं खलु। अग्रे कथयति तत्र अपत्यशब्दः पुत्रे एव रूढः इति पक्षे अनिष्टं प्रपञ्चयति। एवं खलु। स एव विषयः। यद्यपि व्याख्यात्रा सर्वमपि पूर्वम् उक्तं वर्तते, तथापि परन्तु तदेव मया उक्तं व्याख्यात्रा पूर्वम् अस्माकं सरलतायै उक्तं, परन्तु तत् कुतः उक्तं? तत् तेन मूलं दृष्ट्वैव खलु उक्तम्। अतः तद् इदानीं मूलकारः स्वयमेव तत्र ग्रन्थकारः प्रतिपादनं कुर्वन् अस्ति। नाम तत्र अपत्यशब्दः पुत्रे एव रूढः, पुत्रार्थे एव रूढः भवति इति यः पक्षः अस्माभिः, कोशानुसारी पक्षः यः अस्माभिः दृष्टः, तस्मिन् पक्षे कथम् अनिष्टः भवितुम् अर्हति, अनिष्टापत्तिः कथं भवितुम् अर्हति इति एतस्य प्रवञ्चनं करोति। इति पक्षे अनिष्टं प्रपञ्चयति। किं प्रपञ्चयति तद् अग्रे पश्यन्तु। मूले पितुरेव इत्यादिना औपगवाद् इञ इति स्यात् इति। तत्र मूले द्रष्टव्यं। प्रथमां पङ्क्तिं पश्यन्तु। नाम द्वितीयः यः श्लोकः, तस्मात् द्वितीयात् श्लोकात् अनन्तरं या प्रथमा पङ्क्तिः अस्ति तां पङ्क्तिं पश्यामः। किम् उक्तवान्? पितुः एव अपत्यम् इति पक्षे। एवं खलु। हि अस्ति खलु अग्रे। पितुः एव अपत्यम् इति पक्षे हि
उपगोस्तृतीये वाच्ये औपगवात् इञ। एवं खलु? पङ्क्तेः अर्थः सरलः, पूर्वं चर्चितः वर्तते, व्याख्याता अपि कथयति, पश्यन्तु। अतः इञ इत्यनेन इति शेषः इति। तत्र भावं कथयति, नाम पङ्क्तेः अर्थं कथयति, इतोपि भावार्थं कथयति पङ्क्तेः। औपगवादेव इञ स्यात्, न तु उपगोः अण इत्यर्थः इति। एवं खलु? नाम आदौ उपगुशब्दात् तस्य पुत्रार्थे औपगवशब्दः साधनीयः, पुनः औपगव इत्यस्मात् शब्दात् इञ प्रत्ययः स्यात् यदि उपगोः तृतीयस्थानापन्नः कश्चन विवक्षणीयः तर्हि। एवं खलु? तृतीयस्तु उपगुं प्रति अपत्यत्वाभावादिति भावः। नाम तृतीयः यः वर्तते तस्य कृते तु तस्य अपत्यत्वमेव नास्ति। कुतः? यतः पुत्रः एव पत्यरूपः भवति। एवं किल? चतुर्थे त्वित्यतः पूर्वम् उपगोः इति शेषः इति। चतुर्थे तु नाम चतुर्थे अपत्ये नाम गोत्रस्थानीयः यः चतुर्थः इत्यतः पूर्वं, तत्र मूले यदुक्तं, मूले पश्यन्तु, चतुर्थे इत्यतः पूर्वम् उपगोः इति शेषः, नाम उपगोः इति योजनीयम्। उपगोः चतुर्थे नाम अग्रिमा या पङ्क्तिः वर्तते तत् उपगोः इत्यपि योजनीयम् इत्यर्थः। अस्तु, अग्रिमायाः पङ्क्तेः स्पष्टीकरणमपि भविष्यति। एषः व्याख्याता चतुर्थे इत्यतः, नाम चतुर्थेत्युत्यतः इति अग्रिमायाः पङ्क्तेः विवेचनाय प्रविष्टः। एतावत् सः उक्तवान्, परन्तु मूलमपि पश्यन्तु भवन्तः, प्रथमां पङ्क्तिं किम् उक्तवान्? पितुः एव अपत्यम् इति पक्षे, नाम पितुः एव पुत्रः यः वर्तते सः एव तत्र अपत्यत्वं भजते इति पक्षः यः प्रथमः कथयति। उपगोस्तृतीये, नाम उपगोः प्रथमः, द्वितीयः तस्य पुत्रः, तृतीयः तस्य यः पौत्रः, तद्वाच्ये औपगवशब्दात् इञ स्यात्। एवं खलु? अतीव सरला पङ्क्तिः मूले अस्ति। नाम उपगोः अपत्यम् इत्यस्मिन् अर्थे अण् औपगव, तस्मात् औपगव इत्यस्मात् पुनः अत इञ, अदन्तत्वात् इञ सति इञ स्यात्, औपगविः इति अनिष्टः प्रयोगः स्यात् इति पूर्वं यथा अस्माभिः पठितं तदेव अस्ति, अन्यत् किमपि नास्ति। तत्र विशिष्टया शैल्या अमुना केन व्याख्यात्रा तस्य भावः उक्तः, नाम सोऽपि सरलः एव। पुनः पश्यन्तु, औपगवा व्याख्यायाम् औपगवादेव इञ स्यात्, न तु उपगोः अण इत्यर्थः। नाम उपगोः, न तु उपगोः अण इत्यर्थः इत्यस्य कः भावः? नाम उपगोः गोत्रापत्यार्थे अण न भविष्यति, परन्तु औपगव इत्यस्मादेव गोत्रापत्यार्थे अदन्तत्वात् अनिष्टः इञ भविष्यति इत्यर्थः। खलु? तृतीयस्तु उपगुं प्रति, तृतीयस्य उपगुं प्रति उपगुं प्रति अपत्यत्वाभावादिति भावः। तृतीयः यः वर्तते सः तु उपगोः अपत्यभूतः नास्ति। कथमेवं? कोशानुसारिणं पन्थानम् आश्रित्यर्थः। अतः एषा अनिष्टापत्तिः भवति इत्यर्थः। एवं खलु? अग्रे कथयति, चतुर्थे व्याख्याता कथयति, चतुर्थेत्युत्यतः पूर्वम् उपगोः इति शेषः इति उक्तः एव मया विषयः। नाम उपगोः इति तत्र योजनीयं। यतः पूर्वं किमुक्तं? पूर्वस्यां पङ्क्तौ पश्यन्तु, उपगोः तृतीये वाच्ये, तर्हि अत्र किं वक्तव्यम्? उपगोः चतुर्थे वाच्ये इति योजनीयम् इत्यर्थः। कुतः? पङ्क्तेः इतोपि स्पष्टतार्थम् इति। कथयति, अजीवज्येष्ठ इति। पश्यन्तु, चतुर्थे तु अजीवज्येष्ठे, त्वज्जीवज्येष्ठ यण् वर्तते तत्र। चतुर्थे तु अजीवज्येष्ठे, तत्र समग्रां पङ्क्तिं पठामः, यद्यपि अग्रे वदिष्यति। चतुर्थे त्वजीवज्येष्ठे मृतवंशे वा औपगवेः फक्, नाम औपगवि इति यत् साधितम् इकारान्तं, तस्मात् इकारान्तात् ञञोश्च इत्यनेन फक् प्रत्ययः स्यात् इति तत्र काचिदापत्तिः प्रकट्यते। अस्तु, अस्याः अग्रिमायाः पङ्क्तेः
स्पष्टीकरणम् अग्रिमे पाठे भवति। अद्यतनपाठे तावत् वयम् एतावन्तमेव विषयं विचार्य अग्रे स्पष्टीकरिष्यामः। इतोपि अग्रिमेण नाम मूलस्य विवेचनेन पूर्वं व्याख्यात्रा यद्यदुक्तम् एतावता तस्य इतोपि दार्ढ्येन स्पष्टता बुद्धौ च स्थितिः भविष्यति। अतः एतावन्तं विषयं वयं बुद्धौ स्थापयामः, अग्रिमाय पाठाय च सिद्धाः स्याम। मङ्गलम् अत्र भवति। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते इत्येवञ्च तत्र तत्र अपत्याधिकारप्रकरणस्य अयं 13 पाठः तत्र समाप्तिं गतः। अग्रिमे पाठे पुनः मिलामः। नमः सर्वेभ्यः श्रोतृभ्यः।